बभूवते तनुः शिवासरव्यायातपतयानो रुद्रमणया याते रुद्रशिवातनो रघोरापापकाशिनी तया नस्तनुभासन्तमया गिरिसन्तापिजाकसीः यामिषं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रतां गुरुमाहिकं सेप्रशं जगदो शिवेन वचसा त्वा गिरिसाच्चापधामसि यथा नः सर्वमिज्जगदक्ष्मकं समना असदो अध्यभोजदति वक्ता प्रथमो दैव्योऽभिषक् अहीकस्य सर्वाञ्जन्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणबुत बभ्रस्वमङ्गलः एचेमाकं रुद्राभितो दिक्षुश्रता सहस्रो वैशाखं हेडयमहे असह्योपसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नतः आर्यः उदैनं विश्वाभूतानि सुदृष्टो मृडयातनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानोऽहं देभ्यो करं नमः परमुञ्च धन्वनत्स्वमुभयोर्नार्तयोर्ज्यां याश्च देहश्च शप्पराता भगवो वप अवदच्च धनस्वकं सहस्राक्षसदशेषुधे निसीर्य सल्याना